श्री ब्रह्म ईश्वर परम कृष्ण सच्चिदानंद विग्रह अनादिरादिर गोविंद सर्व कारण सत्प्रसुकल्प वृक्ष लक्षावृतेषु सुरभेर विपा
यद्भावभावितधियो मनुजास्तथैव सम्प्राप्य रूपमहिमा सलयानभूषः सुप्तेर्ममेव निगमं प्रतिगच्छन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मय रसप्रतिभाविताभिः ताभिर्यदेव निजरूपतया कलाभिः गोविन्दमादिपुरुषं नानावतारमखरोढुवनेषु कृष्णस्वयं तमहं भजामि आनन्दचिन्मय रसात्मकवनहसु यः प्राणिनां प्रतिपदं स्मरतामुपेत्य लीलायितेन भुवनानि जयविरेता छायेव यस्य भुवनानि विवर्ति दुर्गा इच्छान कारणानवजले भजति स्म योगः विष्णुर्महांसमिह यस्य गलाविशेषो जगदण्डविधानकर्ता गोविन्दमादिपुरुषं गोविन्दमादिपुरुषं भजामि यच्चक्षुरेश सविता सकलग्रहाणां गोविन्दमादिपुरुषं भजामि यं हाथ होंगे सहस्रशतसंभ्रमसेव्यमानं तमहं भजामि आदिपुरुषं तमहं भजामि अङ्गद्वैतमच्युतमनादिमनन्तरूपं वायोरथापि मनसो मुदिपुङ्गवानचयाय पुरुषं तमहं भजामि सदैव हृदयेषु विलोकयन् परमः कुमार्यो सुधादिविभूतिभिन्नं विशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा तदिविकारविशेषयो यस्तादृगेव हि च विश्वतया विभक्ति गोविन्दमादिपुरुषं भजामि
इन्हों ताक दूं माता जी इन्हों ताक Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama. Shri Swagatam Krishna Swagatam Krishna Shri Swagatam Krishna Swagatam Krishna Swagatam Krishna Swagatam Krishna Swagatam Krishna Haribo! Happy birthday to you, Happy birthday to you, Happy birthday! Happy birthday! Happy birthday! Happy
Bye.
Krishna Jai.
Krishna Krishna Hare Hare